श्रीगुरुभ्यो नमः हरिः ओम् अथ चतुर्थोऽध्यायप्रारम्भः इन्द्रादिस्तुतिः अथ ध्यानम् हरिः ओम् कालाभ्राभां कटाक्षैररिकुलभयदाम् मौलिबद्धेन्दुरेखां शङ्खं चक्रम् कृपाणम् त्रिशिखमपि करैरुद्रहं तीम्म त्रिनेत्राम् सिं वास्कंधाधिरूढां त्रिभुव नमखलं तेजसा पूरयन्तिं ध्याये दुर्गां जयाख्यं त्रिदशपरिवृतां सेविताम् ओम ऋषिरुवाच शक्रादय असुर गणानि हितेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या ताम तुष्टो प्रणाति नम्र शिरोधारासा वाग्भ प्रहर्ष पुलकौद्गम देहाः देव्याय यया ततमिदं जगदात्मशक्तिः निःशेष मूर्ति समूह मूर्तिया तामंबिकामखिल देव महर्षि पूज्या भक्तिया नास्म विदधा शुभा निशान यहाम भगवान हरश्च नि तो मालम बलंच सा चंडिका अखिल जगत परिपालनाय नाशाय चा शुभव भयस्म मतिम करोतो या श्री स्वयं सुकृतीनाम भुवनेष्ट लक्ष्मी पापात्मनां कृतधियाम हृदयेषु बुद्धिहि श्रद्धा सताम कुलजन प्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवी विश्व किं वर्णयाम तव रूपमचिन्त्य मे तत् किं वीर्यम सुरक्षय कारि भूरि किं चरितानि तवाति यानि सर्वेषु देव्यसुरदेव गणादिकेषु

तृप्ति प्रयाति सकलेशु स्वाहा दिवी स्वाहाण से तृप्ति हेतु एव जन स्वधा या मुक्ति हेतु विचित अभ्यस्य से सुन्यतेन्द्र तत्व सारे मोक्षार्थी बिर मुनि वीर समस्त दोषै विद्यासिसा भगवती परमाहि देवी शब्दात्मिका सुविमलर्ग जुशाम निधानं उद्गीथरम्य पवद पाठवतां त्रै भगवती यी भगवतीय वर्ताजगता परमात्री मेधासी देवी विदिताखिल सारा दुर्गासी दुर्गभव सागर नौरसंगा श्रीकैटभारी हृदयधिवासा गौरी तमेव शशि

प्राणनुमोच महिषस्तती कैर्जीव्य गुप्तांतकदर्शन देवी प्रसीद परमाति भवाय सज्ञ विनाशयसी कोपति कुलला विज्ञातमेतदुुन यदस्तमेत बलम सुविफुल महिषासुर से ते सम्मता जनपदेशु धनानि तेषां शाम, तेषां शांसि न चे सीदति धर्मवर्गः धन्यास्त एव निभृतात्म भृत्यदारा एषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादः सदा लोकत्रये विफलदाननु देवितेन दुर्गे स्मृता हरसि भीतिमशेषजंतो स्वस्थैः स्मृता मतिमतीव शुभं ददासि दारिद्र्य दुःख भय हारिणि ताका त्वदन्या सर्वो प्रकार करणाय सदार्द्रचित्ता ये विरहातेर्जगुदपयति सुखं तथाइते कुर्वन्तु नाम नरकाय चिराय पापं संग्रामवृत्तुम् अधिकम्य दिवं प्रयान्तो मत्वेति नो नमहितां विनिहंसि देवी दृष्टैव चन्न भवति प्रकरोति भस्म सर्वासुरा नरिशु यत्र हिणोशिष त्रम लोकन प्रयांत लोकांत प्रयातुरि पवोपि शिषस्त्र पूता इत्थं मतिर्भवति देशपिते अतिस्वासाद्धी खड्ग भानिकरविस्फुरणैः स्थतोऽग्रैः शूलाग्रकान्तिनिवहेन दृशो असुराणां यन्नागताविलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देविशीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तदेव पराक्रमाणां वैरिष्वपि

चित्ते कृपा समर निष्ठुरता च दृष्टा त्वयैव तो देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मुदसुरारि भवं नमस्ते शूलेन पाहि देवी पाहि खड्गेन चाम्बिके ण्डास्वनेन नः पाहि चापचाज्ञानिस्त्वनेन च प्राच्यां रक्ष वीच्यां चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि ते रक्षां स्मास्तथा भुवम् खड्गशूलगदादी यानी चास्त्राणि ते अंबिके करपल्लव संगीनी तैरस्मा रक्ष सर्वत ओं ऋषिर्वाच एवं स्तुता सुरैर्दिव्य कुसुमैर्नंदनोद्भव अर्चिता जगता धात्री तथा गंधानुलेपन

यमर्त्य स वैरेस्ताष्यच्च मलानि विभविधन धनदारिदादि रुद्धये सत्सन्ना भवे सर्वदा अंबिकेम ऋषिर्वाच अर्थे दर्थे तसे चुक्ता भद्रका बभूवाम